नमस्कारः। स्वागतम्। श्रीगणेशाय। अग्रिम श्लोकं प्रति वयं गच्छामः। एतावता 6 श्लोकाः अस्माभिः पठिताः। सर्वे श्लोकाः अधिगताः बुद्धिस्थाः जाताः इति भावयामि। नो चेत् पुनः स्मरणं कुर्मः, पठामः। ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः महान्तिपातकान्याहुः संसर्गश्चापि तैः सह। केचन विषयाः श्लोके पुनः पुनः आयान्ति। उदाहरणार्थम् अत्र स्तेयम् इति अस्ति। स्तेयं नाम चौर्यं न कर्तव्यम् इति। एवम् एतादृशविषयाः भिन्नभिन्नश्लोकेषु विभिन्नरूपेण निरूपिताः, सोदाहरणं प्रदर्शिताश्च उदाहरणसहितं। परन्तु अन्यरूपेण भिन्नभिन्नश्लोके प्रकारान्तरेण पुनः ते विषयाः आगच्छन्ति। तेन अस्माकमपि पुनः तादृशविषये स्पष्टता भवति। तत्र सुरापानम् इति पदमागतं, स्तेयम् इति अस्ति। एतत् सर्वं पापकरम् इति पुनः वदन्ति। एतत् ह्यः परह्यः अपि अस्माभिः दृष्टः श्लोकः भिन्नप्रकारेण अन्यश्लोके आसीत्। पुनः पठामि। ब्रह्महत्या सुरापानं स्तेयं गुर्वङ्गनागमः महान्ति पातकानि आहुः संसर्गः च अपि तैः सह। पुनरपि एकवारं पदविभागः। ब्रह्महत्या सुरापानं स्तेयं, सुरापानम् इति एकं पदं, स्तेयं गुरु अङ्गनागमः, गमः इत्युक्ते गमनं, गुरु अङ्गनागमः, गुर्वङ्गनागमः एकमेव पदं तद्। गुर्वङ्गनागमः महान्ति पातकानि आहुः संसर्गः च अपि तैः सह। संसर्गः च अपि, अत्र पदत्रयमस्ति। संसर्गः पूर्वमपि एतद् पदमागतं, सहवासः इति। संसर्गः, संसर्गः च, संसर्गश्च, च अपि चापि इति सवर्णदीर्घसन्धि। संसर्गश्च अपि संसर्गश्चापि। पातकानि आहुः, अत्रापि पदविभागः। पातकानि आहुः पातकान्याहुः इति सवर्ण यण् सन्धिः। पातकानि आहुः पातकान्याहुः। अत्र हत्या इति हननम् इति अर्थः। हननम्, अङ्गना स्त्री, पातकं पापम्। सुरापानम् एतत् सर्वं ज्ञायते। स्तेयम् इत्युक्ते चौर्यम् इति पूर्वम् आगतम्, अतः अत्र नैव लिखितं कठिनपदार्थे। पातकानि इत्युक्ते पापानि, आहुः इत्युक्ते वदन्ति, क्रियापदमेतत्। आहुः वदन्ति, वदति वदतः वदन्ति। लट्लकारः नाम वर्तमानकालः, प्रथमपुरुषः, बहुवचनम्। आहुः इत्यस्य अर्थः आहुः। पातकानि आहुः संसर्गः च अपि तैः सह। पुनरेकवारं। ब्रह्महत्या सुरापानं स्तेयं गुर्वङ्गनागमः महान्ति पातकानि आहुः संसर्गः च अपि तैः सह। कठिनपदार्थः दृष्टः। एकवारम् अन्वयम् अत्र पठित्वा पुनरपि वयं श्लोकं प्रति गच्छामः। अत्र श्लोकदर्शनादेव अर्थः यथा अवगम्येत तथा अस्माभिः प्रयत्नः करणीयः। ब्रह्महत्या सुरापानं स्तेयं गुर्वङ्गनागमः। एवम् अत्र 4 पदानि वर्तन्ते, 4 विषयाः। ब्रह्महत्या सुरापानं स्तेयम् इत्युक्ते चौर्यकरणं, गुर्वङ्गनागमः गुरोः पत्न्याः
सहवासः इत्यर्थः। गुरोः भार्यायाः सहवासः, गुरोः अङ्गनागमः इत्युक्ते तथा सहवास। एतानि महान्ति पातकानि, महत् पापम् इति वदन्ति पूर्वजाः, ज्येष्ठाः, श्रेष्ठाः, विद्वांसः, पण्डिताः इत्यर्थः। एतद् वदन्ति। किं वदन्ति? एतानि महान्ति पातकानि, महत् पापम् इति। एतानि चत्वारि, पातकम् इत्युक्ते पापं, पातकानि आहुः वदन्ति। तैः सह संसर्गः च अपि, तैः सह संसर्गः च अपि, अपि पातकानि इति पुनः अत्र अध्याहारः। तैः सह इत्युक्ते अत्र उक्तैः प्रथम पूर्वार्धे, श्लोकस्य पूर्वार्धे ब्रह्महत्या ये ब्रह्महत्यां कुर्वन्ति, ये सुरापानं कुर्वन्ति, ये चौर्यं कुर्वन्ति, ये गुरोः पत्न्याः सहवासं कुर्वन्ति, तैः सह सम्पर्कः इति। ये एतादृश पापानि आचरन्ति तादृशजनैः सह तादृशजनानां सहवासः अपि पातकमेव इति। अत एव तैः सह संसर्गः अपि, ये एतादृश पापम् आचरन्ति तैः सह संसर्गः अथवा तेषां सहवासः अपि महत् पापमेव, तैः सह संसर्गः अपि पातकं भवति इति अत्र एवं लिखितमस्ति अध्याहारः। स्वयं एवं करणेन तु पापमेव, परन्तु ये तादृश पापं कुर्वन्ति तैः सह संसर्गः, तेषां सहवासः, तैः सह स्नेहः वा अथवा व्यवहार यत्किमपि तदपि महत् पातकमेव, महत् पापजनकम् इति आहुः वदन्ति। पातकानि इति बहुवचनम् अस्ति। पातकानि आहुः, आहुः अत्र कर्तृपदं केऽपि पूर्वजाः, श्रेष्ठाः, विद्वांसः, ऋषयः इति एवं वक्तुं शक्यते। आहुः वदन्ति इति एवम् एषः लट्लकारः वर्तमानकालः प्रथमपुरुषः बहुवचनम्। एतद् विशेषम् अत्र भाति। एवं वयं सामान्यतः वदति, वदतः, वदन्ति, करोति, कुरुतः, कुर्वन्ति, एतादृश रूपाणि वयं पठितवन्तः। किन्तु अस्य किञ्चित् विशेषता अस्ति। आहुः इत्यनेन न ज्ञायते। आह, आहतुः, आहुः इति एवं रूपं भवति। इत्युक्ते वदति, वदन्तः, वदन्ति इत्यर्थः। वयं सामान्यतः महाकाव्येषु अथवा अन्यान्य ग्रन्थेषु पठामः तत्र एवम् आह इति। आह इति अव्ययमपि अस्ति, भूतकालार्थे अव्ययमपि अस्ति। भवन्तः कोशम् उद्घाटयन्ति चेत् तत्र दृश्यते आह इति अव्ययं, भूतकालार्थं सूचयति। उक्तवान् इति अर्थे, अवदत् इत्यर्थे आह इत्यपि अस्ति। मया उक्तमासीत् संस्कृतकोश.com इति, सर्वे तत्र डौन्लोड् कृतवन्तः वा अहं न जानामि, कृपया तत् स्थापयन्तु। यदा कदापि सन्देहः भवति चेत्, जिज्ञासा भवति चेत् तस्य दर्शनेन अस्माकं ज्ञानवृद्धिः भवति इति। एवम् आह इति भूतकालार्थसूचकम् अव्ययमस्ति। अत्र किम् आहुः इति लट्लकारः प्रथमपुरुषः बहुवचनम्। आह, आहतुः, आहुः। अत्र भवन्तः क्रियापदकोशम् अथवा सिद्धान्तकौमुदी इत्यादिषु तत्र रूपाणि द्रष्टुं शक्नुवन्ति। यथा वदति इत्यस्य क्रियापदस्य वद धातुः भवति, अत्र आहुः इत्यस्य क्रियापदस्य धातुः ब्रून् इति धातुः भवति। ब्रून्, ब्रवीति, भवन्तः श्रुतवन्तः स्युः। ब्रवीति इत्यस्य अर्थः एव आह इति अत्र भवति। सो ब्रून् व्यक्तायां वाचि इति धातुः विशेष धातुः, अतः उद्धरन्ति अस्मि। वस्तुतः अत्र जानामि, अरुण कुमारः वा कश्चन वदति स्म क्रियापदस्य अर्थः न दत्तः इति, अत्र दातव्यमासीत् एतद्। आहुः वदन्ति इत्यर्थः।
सः अत्र अस्ति चेत् शृणोतु महोदय। आहुः इत्यस्य वदन्ति इत्यर्थः। अस्य क्रियापदस्य धातुः भ्रूञ् धातुः, भ्रूञ् व्यक्तायां वाचि एतद् उभयपदी भवति। अस्य ब्रवीति इत्यपि रूपं भवति, आह इत्यपि रूपं भवति। आह, आहतुः, आहुः, एवं द्विधा अपि अत्र अस्ति। आह, आहतुः, आहुः, आत्थ, आहतुः, ब्रूत, ब्रवीमि, ब्रूवः, ब्रूमः इति एवं रूपाणि भवन्ति। अत्र नाम इदानीं तिङन्तमिति वदामः। पीतः अन्ति, सीतः तामीवः मः, तिङन्तमिति वदामः। प्राय एतावदधिकम् अत्र नावश्यकम् अस्यां कक्षायां, परन्तु तत्र तिङ् इति अस्ति। परस्मैपदिनः नवरूपाणि, आत्मनेपदिनः नवरूपाणि योजयित्वा तिङ् रूपं भवति। तत्र परस्मैपदी एवं ब्रवीति इत्यत्र तीतः, अन्ति, सीतः एवं पञ्चरूपाणां भ्रूञ् इत्यस्य आह आदेशः भवति। तद् गच्छति, एतत् आह आगच्छति, अत एव आह, आहतुः, आहुः इति तत्र रूपं भवति। एवं प्रथमपुरुषे एकवचनं, द्विवचनं, बहुवचनं, मध्यमपुरुषे एकवचनं, द्विवचनं, अनन्तरं तत्र किं ब्रूत इति आह, आहतुः, आहुः, आत्थ, आहतुः, ब्रूत, ब्रवीमि, ब्रूवः, ब्रूमः इति भवति। पञ्चरूपाणि आह आदेशं प्राप्नुवन्ति। अनन्तरं ब्रूत इति भवति। एतद् विशिष्टम् अस्ति इत्यतः किञ्चित् उक्तम्। अत्र बहु कष्टं स्वीकरणीयं नास्ति। अत्र आहुः इत्युक्ते वदन्ति इत्यर्थः। तो अस्य क्रियापदस्य धातुः, अकस्मात् प्रश्नः भवति परीक्षायाम्, आहुः अस्य धातुः कः इति, अथवा आह इत्यस्य, तदा भ्रूञ् धातुः इति वक्तुं शक्यते। अत्र न लिखितं, मया लेखनीयम् आसीत् वस्तुतः एतद् आहुः। अस्तु, वदन्ति इत्यर्थः। संसर्गः च अपि तैः सह। पुनः अत्र आह, आहतुः, आहुः इत्यत्र भ्रूञ् धातुः ब्रवीति इति रूपं तु अस्ति एव, एतद् आह इति अपि अस्ति, एवम् उभयता अपि भवति। तैः सह संसर्गः अपि पातकं, पापजनकम् इत्यर्थः। एतानि पापकार्याणि ये कुर्वन्ति तैः सह सहवासः, तेषां सहवासः, तैः सह संसर्गः अपि महत्पातकम् इति ज्येष्ठाः वदन्ति इति तात्पर्यम्। च अपि, चापि सवर्णदीर्घसन्धिः, संसर्गः च, संसर्गश्च शुत्वसन्धिः। भावार्थः: ब्रह्महत्याकरणं, सुरापानं, चौर्यं, गुरोः पत्न्याः शरीरसङ्गः, अङ्गनागमः इति इतोपि सरलतया लेखितुं न शक्यते, अतः एवं लिखितं। सहवासः च घोरं पातकम् इति वदन्ति। ये एतादृशं पापं कुर्वन्ति तेषां सहवासः अपि पापाय भवति। ये एतादृश पापं कुर्वन्ति तत्र तेषां सहवासः अस्माभिः न कर्तव्यः, तदपि पापजनकमेव। एवं ब्रह्महत्या, सुरापानं, स्थेयं, गुरुवङ्गनागमः, महान्ति, पातकानि आहुः, पातकानि आहुः, पातकान्याहुः, अत्र पूर्वमेव उक्तं यण् संधि, पातकानि इति बहुवचनं। संसर्गः च अपि तैः सह। अग्रिम श्लोकं गच्छामः। 62। मनस्यन्यत् वचस्यन्यत् कर्मण्यन्यत् दुरात्मनाम्, मनस्येकं वचस्येकं कर्मण्येकं महात्मनाम्। एतदेव भिन्नरूपेण अपि कश्चन श्लोकः अस्ति। मनसि वचसि काये इति एकम् आगच्छति। अस्तु, अत्र मनसि अन्यत् पदविभागः। मनसि अन्यत्, वचसि अन्यत्, कर्मणि अन्यत्, दुरात्मना भवति इति अर्थः। अथवा वर्तते, अस्ति, भवति इति अत्र क्रियापदं नास्ति, अध्याहारः करणीयः। मनसि अन्यत्, वचसि अन्यत्, कर्मणि अन्यत्, दुरात्मनां। मनसि एकं, वचसि एकं,
कर्मणि एकं महात्मनां कन्नड भाषायां हेळोदोन्दु माडोदोन्दु इत्युक्ते तात्पर्यं वदामि यतः अत्र बहुभाषाभाषिणः वर्तन्ते अस्यां कक्षायां कथनमेकं करणमेकम् इति अस्य तात्पर्यं परन्तु अत्र यद् वदामः तदेव कर्तव्यमिति अस्माकं कथनस्य किञ्चित् मूल्यं भवेत् यदुक्तं तदेव करणीयं तथा यदि अन्यत् भवति तर्हि वयं दुरात्मानः भवेम महात्मानः न भवेम मनसि अन्यत् वचसि अन्यत् कर्मणि अन्यत् भिन्नभिन्नमेव भवति केषां दुरात्मनां मनसि अन्यत् वचसि अन्यत् कर्मणि अन्यत् वर्तते अत्र एवं लिखितमस्ति अन्वये दुरात्मनां मनसि अन्यत् वचसि अन्यत् कर्मणि अन्यत् वर्तते महात्मनां नाम महापुरुषाणां दुरात्मनां दुष्टानां महात्मनां महापुरुषाणां सज्जनानाम् इति वक्तुं शक्यते मनसि एकं वचसि एकं कर्मणि एकम् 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 इत्युक्ते तत् समानम् इत्यर्थः भिन्नं भिन्नं न तद् यद् मनसि भवति तदेव वचसि भवति तदेव कर्मणि भवति ते न परिवर्तन्ते एकं वर्तते मनसि अन्यत् मनस्यन्यत् यण्सन्धिः सर्वत्र वचसि अन्यत् वचस्यन्यत् कर्मणि अन्यत् कर्मण्यन्यत् दुरात्मनां सो मनस्यन्यत् वचस्यन्यत् कर्मण्यन्यत् केषां भवति दुरात्मनां भवति मनस्येकं वचस्येकं कर्मण्येकं महात्मनां भवति महात्मनां मनसि एकं वचसि एकं कर्मणि एकं भवति अथवा वर्तते अस्ति इत्यर्थः अत्र कठिनपदार्थे दुरात्मनां दुष्टानां वचसि वचने कर्मणि कार्ये अत्र सर्वेषां पदानाम् अर्थः नैव लिखितः अत्र वदामि बहु एकैक स्लाइड्स् तदर्थमेव भवति अत्र वदामि मनसि वचसि कर्मणि अत्र पूर्वमपि एतत् पदं मया उक्तमासीत् मनः इति सकारान्त नपुंसकलिङ्गं मनस् शब्दः मनः मनसि मनांसि तथैव वचः वचः वचसि वचांसि एवं मनस् शब्दस्य सप्तमी विभक्तिः एकवचनं मनसि अन्यत् मनस्यन्यत् वचसि अन्यत् वचस्यन्यत् वचः तस्य सप्तमी विभक्तिः एकवचनम् अत्र कर्मणि कर्म कर्मणि कर्माणि कर्मन्निति नपुंसकलिङ्गं कर्म कर्मणि कर्माणि इति तत्र सप्तमी विभक्तिः एकवचनं कर्मणि कर्मणि प्रयोगः इत्यपि वयं पठामः कर्मणि अन्यत् सर्वत्रापि यण्सन्धिः वचसि अन्यत् क्षम्यतां मनसि अन्यत् वचसि अन्यत् कर्मणि अन्यत् दुरात्मनां तथैव मनस्येकं वचस्येकं कर्मण्येकं महात्मनां भवति अन्यत् इति अर्थः सरलः अस्ति महात्मनां दुरात्मनाम् इति षष्ठी विभक्तिः बहुवचनम् उभयत्रापि पुल्लिङ्गः नकारान्तः दुरात्मन् महात्मन् मनस्यन्यद् वचस्यन्यद् कर्मण्यन्यद् दुरात्मनां मनस्येकं वचस्येकं कर्मण्येकं महात्मनाम् इति अस्य श्लोकस्य भावार्थः दुष्टाः दुरात्मनाम् इत्यस्य दुष्टाः यद् वदन्ति तत् न कुर्वन्ति तेषां मनसि अपि अन्यदेव भवति मनसि किमपि भवति कथनं किमपि भवति व्यवहारे अन्यत् कार्यम् अन्यदेव भवति किन्तु महात्मनां वचसि अत्र न लिखितं वस्तुतः कर्मणि इत्यपि आवश्यकं किन्तु महात्मनां वचसि मनसि कार्ये च
एकरूपता भवति। अतएव अत्र एकम् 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 इत्युक्ते समानं भवति इत्यर्थः। मनसि यद् भवति तदेव वाक्यरूपम् आगच्छति, तदेव वदन्ति ते। यद् वदन्ति तदेव कार्यरूपम् आनयन्ति अथवा कर्मणि दर्शयन्ति। तत्र भिन्नता न भवति। एकम् एवं करोमि इति उक्त्वा अन्यद् न कुर्वन्ति। यद् वदन्ति तदेव कुर्वन्ति महात्मानः, सज्जनाः, सत्पुरुषाः। अतः वयं यद्वदामः तदेव कुर्मः चेत्, तदेव मनसि अस्ति चेत् महात्मानः इत्यर्थः। अस्माकं इवाल्युयेशन् इति वदामः, मौल्यमापनं वयमेव कर्तुं शक्नुमः। वयं यद् वदामः तदेव कुर्मः वा इति। किन्तु समाजे वयं बहून् जनान् पश्यामः, कदाचित् यद् वदन्ति तद् न कुर्वन्ति। भाषणमात्रे भवति सभायां, तस्य व्यवहारपथ आनयनं न भवति। एवं तत्सर्वम् एतेषां लक्षणं, दुरात्मनां लक्षणम् इत्यर्थः। मनसि अन्यत्, वचस्यन्यत्, कर्मण्यन्यत् दुरात्मनां, मनस्येकं वचस्येकं कर्मण्येकं महात्मनाम् इति अस्य श्लोकस्य तात्पर्यम्। अग्रिमश्लोकं गच्छामः। मातापितृभ्यां जामीभिर्भ्रात्रा पुत्रेण भार्यया दुहित्रा दासवर्गेण विवादं न समाचरेत्। पदविभागः। माता पितृभ्याम् एकं पदं, माता पितृभ्यां तृतीया विभक्तिः द्विवचनं। माता पितृभ्यां जामीभिः भ्रात्रा, पदविभागः। जामीभिः भ्रात्रा पुत्रेण भार्यया दुहित्रा दासवर्गेण विवादं न समाचरेत्। कठिनपदार्थम् आदवेव पठामि। भ्रात्रा सहोदरेण, ऋकारान्तः पुल्लिङ्गः भ्रातृशब्दः, भ्राता भ्रातरौ भ्रातरः, पिता पिता पितरौ पितरः एव। भ्रातृशब्दः सहोदरेण, तृतीयान्तम् अस्ति, अत एव ततोदरेण इति। भार्या पत्नी इति अस्ति। दुहित्रा तृतीया एकवचनम् एतद्, अत एव पुत्र्या इति लिखितमस्ति। जामिः भगिनी, अत्र एवं कुलस्त्री इत्युक्ते उत्तमवंशे जाता स्त्री इत्यपि अर्थः अस्ति। किन्तु अत्र कोशेषु भगिनी इत्यपि एवम् अर्थः दृश्यते। अतः अत्र भगिनी इति वयं स्वीकुर्मः। जामीभिः इत्यस्य अर्थः। मातापितृभ्यां एकं पदं, मातापितृभ्यां, मातापितरौ, मातापितृभ्यां सह इत्यर्थः, तैः सह तृतीयान्तं। जामीभिः भ्रात्रा पुत्रेण भार्यया, सर्वत्र तृतीयान्तमस्ति। दुहित्रा, ऋकारान्तः स्त्रीलिङ्गः, दुहितृशब्दः, दुहिता, यद् वयं डॉटर इति कथयामः, पुत्री इति। दुहित्रा, अन्ते प्रश्नं पृच्छन्तु। दुहित्रा दासवर्गेण विवादं न समाचरेत्। केन केन सह विवादः न कर्तव्यः, वादः न कर्तव्यः इति। विवादं न समाचरेत्, सम इति उपसर्गः, आचरेत् तत्र न कर्तव्यः। विधिलिङ्गलकारः, समाचरेत् विधिलिङ्गलकारः, प्रथमपुरुषः, एकवचनं। पदविभागः ज्ञातः। मातापितृभ्यां जामीभिः भ्रात्रा पुत्रेण भार्यया दुहित्रा दासवर्गेण, दासवर्गः इत्युक्ते सेवकः, दासाः, विवादं न समाचरेत्। किं न कुर्यात्? न समाचरेत् अथवा समाचरेत् न समाचरेत्। किं न समाचरेत् अथवा कं, विवादः इति पुल्लिङ्गः, विवादं न समाचरेत्। केन सह इत्युक्ते मातापितृभ्यां सह, जामीभिः सह, भ्रात्रा सह, पुत्रेण सह, भार्यया सह, दुहित्रा सह, दासवर्गेण सह विवादं न समाचरेत्, विवादं न कुर्यात्, कलहं न कुर्यात् इति तात्पर्यम्। पुनरपि पठामः पदशः। मातापितृभ्यां जामीभिः भ्रात्रा पुत्रेण भार्यया दुहित्रा दासवर्गेण, वर्गः इत्युक्ते समूहः,
सेवकसमूहः इति तैः सह विवादं, क्षम्यतामत्र विदादम् इति अभवत्। तावद् सूक्ष्मेक्षिकया पश्यामः तथापि कश्चन दोषः शिष्यते अत्र। विदादं न विवादम् इति भवेत्। अन्वये विवादं न समाचरेत्। अत्र दा इत्यत्र वा करणीयं, विवादं न समाचरेत्, विवादः न कर्तव्यः। कृतं चेत् किं भवति इति अनुभवसिद्धमेव, न कर्तव्यम् इति अत्र आदेशः। मात्रा सह पित्रा सह वादः न करणीयः। जामीभिः सह, अत्र भगिनीभिः सह इति भगिनी इति अर्थः दत्तः अस्ति। भ्रात्रा सह, सहोदरेण सह, पुत्रेण सह, भार्यया पत्न्या सह, अपि च दुहित्रा पुत्र्या सह, सेवकवर्गः यः अस्ति, ये कर्मचारिणः भवन्ति, तैः सह विवादं न समाचरेत्। यः विवादं न करोति सः ज्ञानी, पण्डितः, बुद्धिमान् इत्यर्थः। वृथा तत्र विवादस्य फलम् अन्यदेव भवति। अतः सर्वदापि वादेन वा कलहेन वा वयं जेतुं न शक्नुयाम। कुत्रचित् प्रीत्या स्नेहेन जेतव्यं, स्नेहेन किम् अस्माकं कार्यं साधनीयम्। तत्र प्रश्नः भवेत्, सर्वत्र स्नेहेन भवति वा इति। तत्र योधाः भवन्ति देशस्य सीमायां, तदर्थं सामदानभेददण्डः एवम् उपायाः सन्ति एव सर्वत्र। तथा भवति, स्नेहेन न भवति चेत् भिन्न भिन्न उपायाः अनन्तरं भविष्यन्ति। किन्तु अत्र तु अस्मिन् श्लोके एवं विवादः न कर्तव्यः, समाचरेत्। चरेत्, चरेत् इति, चरति, चरति इति धातुः सम आ उपसर्गः। चरति, आचरति, समाचरति, स एव अर्थः। चरति इत्युक्ते गच्छति इति, चरगतौ इति धातुः। आचरति इत्युक्ते आचरणं करोति, समाचरति इत्युक्तेपि स एव अर्थः। विधिलिङ्ग्लकारः, प्रथमपुरुषः, एकवचनम्। इदानीम् अस्य भावार्थं पश्यामः। मात्रा सह, पित्रा सह, भगिनीभिः सह, सहोदरैः सह, पुत्रेण सह। अत्र तु एकवचने लिखितं, तात्पर्ये वयं कथमपि वक्तुं शक्नुमः, बहुवचनेपि वक्तुं शक्यते। सामान्यतः एकवचनं सामान्ये उच्यते। सहोदरैः सह, पुत्रेण सह, पत्न्या सह, सेवकवर्गैः सह। वर्गः इत्युक्ते बहवः सन्ति। सः विवादः न कर्तव्यः। वादः विवादः इत्युच्यते, अथवा वितण्डवादः इत्यपि उच्यते। एतादृश चर्चा, वृथा चर्चा वा वादः वा न करणीयः, न समाचरेत्। मातापितृभ्यां जामीभिः, भ्रात्रा पुत्रेण, भार्यया, दुहित्रा, दासवर्गेण च इत्यर्थः नास्ति अत्र। विवादं न समाचरेत्, विवादः न समाचरेत् इत्युक्ते न करणीयः अथवा न आचरणीयः इति तात्पर्यम्। मातापितृभ्यां जामीभिर्भ्रात्रा पुत्रेण, भार्यया, दुहित्रा, दासवर्गेण विवादं न समाचरेत्। दुहित्रा इत्युक्ते पुत्र्या, पुत्र्या। भार्या इति स्त्रीलिङ्गं सर्वं ज्ञातम्। दासवर्गेण न समाचरेत्। अग्रे गच्छामः। माता यस्य गृहे नास्ति, भार्या चाप्रियवादिनी, अरण्यं तेन गन्तव्यं, यथारण्यं तथा गृहम्। सुन्दराणि सुभाषितानि अथवा सुन्दराः श्लोकाः भवन्ति। अद्य अहं हितोपदेशं पठन्ती आसम्। तत्र हितोपदेशस्थाः एव आधिक्येन श्लोकाः अत्र सन्ति। ह्यः पठिताः, परह्यः पठिताः श्लोकाः, अत्यन्तं सर्वमपि बहवः श्लोकाः हितोपदेशतः स्वीकृताः सन्ति। अस्तु, माता यस्य गृहे नास्ति, अत्र सर्वाणि पदानि विभक्तानि एव सन्ति। केवलं च अप्रियवादिनी, चाप्रियवादिनी सवर्णदीर्घ सन्ति। माता यस्य गृहे नास्ति, भार्या च अप्रियवादिनी, अरण्यं
तेन गन्तव्यं यथा अरण्यम्, अत्रापि पदविभागः यथा अरण्यं यथारण्यं सवर्णदीर्घः, यथा अरण्यं तथा गृहम्। गृहम् इत्युक्ते अस्माकं माता अत्यन्तम् आत्मीया भवति। माता अस्ति चेत् सर्वं मातुः समीपे, माता अस्ति चेत् माता एव गृहम्। अत्र यस्य गृहे माता नास्ति, पदविभागः तु कृतः एव अस्ति, अतः पुनः अत्र मया पठितम्। अप्रियवादिनी इति केवलम् अप्रियभाषिणी, अप्रियं वदति, अप्रियं भाषते, तावानेव अर्थः दत्तः। अत्र माता इत्युक्ते अम्बा ज्ञायते, अम्बा इति इत्यपि पर्यायपदम्। अम्बा, अम्बा माता। सामान्यतः स्तोत्रेषु वयं पठामः, जगदम्ब विचित्रमत्र किं, परिपूर्णा करुणास्ति चेमयि अम्बा। तत्र अम्बा इति स्त्रीलिङ्गम्, आकारान्त स्त्रीलिङ्गं, किन्तु सम्बोधना एकवचनम् अम्ब इति भवति। सामान्यतः एतद् अत्यन्त सरलविषयः, अतः वदन्ती अस्मि। सामान्यतः आकारान्त स्त्रीलिङ्गशब्दाः चेत् माला, शाला, रमा, उमा, एवं सर्वत्र रमे, उमे, शारदे, वरदे इति ए भवति सम्बोधना एकवचने। किन्तु अम्बा इत्यस्य अम्बे इति न भवति, अम्ब इत्येव। अतएव जगदम्ब विचित्रमत्र किम् इति वयं स्तोत्रं पठामः, अम्ब। माता जानीयुः भवन्तः, एवमेव उक्तं मया, माता यस्य गृहे नास्ति, भार्या च अप्रियवादिनी, स्त्रीलिङ्गम् अप्रियवादिनी। किमर्थम् इत्युक्ते भार्या। अरण्यं तेन गन्तव्यं यथा अरण्यं तथा गृहम्। यथा राजा तथा प्रजा इति वदामः। अरण्ये कः प्रष्टा अस्ति अस्माकं? कोऽपि प्रष्टा नास्ति, माता अपि नास्ति, अन्येपि न सन्ति। अतः यथा अरण्यं तथा गृहं कदा भवति? यदि माता गृहे नास्ति, अथवा यस्य, यदि इति न, यस्य पुरुषस्य अथवा यस्य जनस्य, यस्याः व्यक्तेः माता गृहे नास्ति। माता अस्ति चेत् सा बहु पृच्छति पुत्रं। सर्वदा पुत्रः यावान् प्रौढः चेदपि मातुः सह बालः एव, पुत्रः भोजनं कृतं वा, तस्य आवश्यकताः सर्वं सा विचारयति। एवं माता यस्य गृहे नास्ति, यस्य मनुष्यस्य इत्यर्थः। अत्र पुरुष पुल्लिङ्गे उक्तम् इत्यतः यस्याः स्त्रियाः विषये न अन्वेति इति तात्पर्यं न। तत् जनरली सामान्यतः पुल्लिङ्गे उक्तमस्ति, यस्य माता गृहे नास्ति। यस्य गृहे इति न, यस्य माता गृहे नास्ति। गृहे यस्य जनस्य माता नास्ति। अस्तु, माता नास्ति, पत्नी वा अस्ति खलु, सा किमपि तस्य भोजनादिकं, तस्य यदावश्यकं यन्नावश्यकं, तस्य आरोग्यं सर्वं विचारयति खलु इति चेत्, सापि न विचारयति, सर्वदा अप्रियमेव भाषते। भार्या च अप्रियवादिनी, प्रियं न भाषते। ह्यः एव एकः श्लोकः आगतः आसीत्, प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः, तस्मात् तदेव वक्तव्यं, वचने का दरिद्रता इति। प्रियं वक्तव्यमिति। भार्या, तत्रापि सा भार्या, अन्य कोऽपि शत्रुः न। भार्या पत्युः भर्तुः प्रियमेव वदेत्, किन्तु सा अप्रियभाषिणी अस्ति, अप्रियवादिनी अस्ति तस्य भार्या। तस्य का स्थितिः? पत्युः भर्तुः। अतः भार्या च अप्रियवादिनी, यस्य गृहे माता नास्ति, माता अस्ति चेत् बहु विचारयति, अपि च पत्नी अपि अप्रियं भाषते, सा कथं तत्र स्थातुं शक्नोति तस्मिन् गृहे? अतः तेन किं कर्तव्यम्? अरण्यं गन्तव्यं। तेन अरण्यं गन्तव्यं। केन अरण्यं गन्तव्यं? यस्य माता गृहे नास्ति, यस्य पत्नी अप्रियं भाषते, तेन अरण्यं गन्तव्यं। किमर्थम् इत्युक्ते, यथा अरण्यं तथा गृहं। गृहम् अपि अरण्यम् इव भवति, कोऽपि भेदः नास्ति। पुनः एवं नैव मन्यन्ताम्, अत्र कक्षायाम् उक्तवन्तः माता नास्ति, अप्रियं भाषते भार्या, तर्हि सर्वैः अरण्यं गन्तव्यम् इति शिक्षिका उक्तवती, तन्नाम अरण्यं गच्छामः इति। एवम् अत्र विनोदः कश्चन अस्ति इति तत्र
अतः तात्पर्यम् एतावदेव। तस्य प्रश्नः कोऽपि नास्ति। अरण्ये यथा अरण्यरोदनम् इति वदामः, कोऽपि न शृणोति, निरर्थकं स यत्किमपि, तद्वदेव गृहं भवति। तस्य सन्तोषः न भवति। माता अपि नास्ति, पत्नी अपि अप्रियं भाषते, अतः कथं सः सन्तोषेण गृहे वसेत्? तदर्थं तेन अरण्यं गन्तव्यं। यथा अरण्यं तथा गृहं। च अप्रियवादिनी चाप्रियवादिनी सवर्णदीर्घः, यथा अरण्यं यथारण्यम्, अत्रापि सवर्णदीर्घः। भार्या इति स्त्रीलिङ्गं प्रथमान्तं प्रथमा एकवचनं, तथैव अप्रियवादिनी अरण्यं तेन गन्तव्यं, तव्यत्प्रत्ययः। यथा अरण्यं तथा गृहं। स्पष्टम् अभवत् इति चिन्तयामि। यस्य गृहे माता न अस्ति, भार्या च अप्रियवादिनी अस्ति, अस्ति इति अत्र नास्ति, अस्माभिः तेन अरण्यं गन्तव्यं, तस्य कृते इति, तस्य इत्यर्थः। यथा अरण्यं तथा गृहं भवति। अरण्ये वक्ता प्रष्टा कोऽपि नास्ति, तद्वदेव गृहमपि भवति। अतः गृहम् अरण्यं समानं खलु, अतः अरण्यं गच्छतु सः इति अस्मिन् श्लोके उक्तम्। भावार्थः। यस्य जनस्य, यस्य इति स्पष्टप्रतिपत्तये, स्पष्टज्ञानाय एवं लिखितं यस्य जनस्य इत्यर्थः। अन्यथा यस्मिन् गृहे इति कदाचित् अन्वयं कुर्युः, तथा न। यस्य जनस्य गृहे माता नास्ति, न विद्यते, न वर्तते, पत्नी च सदा अप्रियमेव भाषते, अप्रियवादिनी इति अस्ति, अप्रियमेव भाषते अथवा वदति, तस्य अरण्यगमनमेव वरम्। वरम् इत्युक्ते योग्यं, श्रेष्ठम् इति। यतः गृहम् अरण्यवत् एव भवति, अरण्यम् इव भवति, अरण्यवत् भवति। अतः अरण्ये स्थितिः गृहे स्थितिः च समाना इति भावः अत्र। अरण्ये वासः गृहे वासः च समानमेव खलु, अतः गृहे स्थित्वा किं करणीयं? तेन अरण्यमेव गन्तव्यम् इति अस्य अर्थः। माता यस्य गृहे नास्ति, भार्या चाप्रियवादिनी, अरण्यं तेन गन्तव्यं, यथारण्यं तथा गृहम्। पञ्चषष्टितमं श्लोकं पठामः। मातृवत् परदारेषु परद्रव्येषु लोष्टवत्, आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः। पदविभागः। मातृवत् परदारेषु, अत्र पदद्वयं। मातृवत् परदारेषु, परद्रव्येषु लोष्टवत्, आत्मवत् सर्वभूतेषु यः पश्यति सः पण्डितः। पुनरपि एकवारं। मातृवत् परदारेषु, परद्रव्येषु लोष्टवत्, आत्मवत् सर्वभूतेषु यः पश्यति सः पण्डितः। अत्र परदारेषु स्पष्टज्ञानाय एवं पदविभागः कृतः। एकं पदं। परदारेषु, परद्रव्येषु लोष्टवत्, आत्मवत् सर्वभूतेषु यः पश्यति सः पण्डितः। कठिनपदार्थः आदौ दृश्यतां। दाराः पत्नी, पूर्वमपि ह्यः परह्यः आगतमासीत्। दाराः इत्यस्य पत्नी इत्यर्थः। लोष्टं मृत्पिण्डं, यत् घटं निर्मातुं मृदः उपयोगः क्रियते, तस्य एकं पिण्डं, गोलम् इति वक्तुं शक्यते, लोष्टम् इति। यथा शिलाखण्डः भवति तथैव मृत्खण्डः एवं ड्रै भवति चेत्, शुष्कं भवति चेत् तद् पिण्डवत् भवति, खण्डवत् भवति। तदेव मृत्पिण्डस्य लोष्टम् इति नाम, मृत्पिण्डम्। सर्वभूतेषु सर्वजीविषु। मातृवत् परदारेषु, मातृवत् इत्युक्ते माता इव इत्यर्थः।
परदारेषु अत्र पर पर इति अस्ति। परदारेषु परद्रव्येषु, परः इत्युक्ते अन्य इत्यर्थः। पूर्वमपि मया उक्तं, कुत्रचित् सन्दर्भानुसारं परः इत्युक्ते तत्र श्रेष्ठम् इति भवति, कुत्रचित् शत्रुः इत्यर्थः भवति, कुत्रचित् अन्यः परद्रव्येषु। एवम् एतदेव संस्कृतस्य सौन्दर्यम्, एकः शब्दः बहुषु अर्थेषु, बहवः शब्दाः एकस्मिन् अर्थे, यथा इदानीम् अस्ति, वर्तते, विद्यते, एकस्मिन् अर्थे बहूनि पदानि भवन्ति, कुत्रचित् बहुषु अर्थेषु एकं पदं भवति। मात्रवत् एव संस्कृतस्य वैशिष्ट्यं जानन्ति भवन्तः। मातृवत् परदारेषु, परदाराः अन्वयं पठामः। परदारेषु मातृवत्, परद्रव्येषु लोष्टवत्, सर्वभूतेषु आत्मवत् यः पश्यति, यः एवं पश्यति इत्युक्ते एवं रीत्या यः चिन्तयति इति सः पण्डितः इति उच्यते। सः पण्डितः अस्ति इति वक्तुं शक्नुमः। ज्ञानी, बुद्धिमान् इति। कथं? मातृवत् परदारेषु, परपत्नीषु का भावना भवेत् इत्युक्ते मातृभावना भवेत्। परस्त्रीणां विषये का भावना इत्युक्ते स माता इव, मातृवत् इत्युक्ते माता इव सा द्रष्टव्या, अन्य भावनया न द्रष्टव्याः। इतराः स्त्रियः, इतराः स्त्रियः इत्युक्ते परदाराः, परस्त्रियः अथवा परेषां पत्न्यः एवं मातृवत् द्रष्टव्याः। मातृवत् परदारेषु। परद्रव्येषु लोष्टवत्, द्रव्यम् इत्युक्ते यत्किमपि सम्पत्तिः, सुवर्णं, धनं, यत्किमपि स्यात्, परद्रव्यं यदस्ति तत् सर्वदा किम् अस्माकं मोहजनकम् अथवा लोभजनकम् इति एवम् आशाजनकं न भवेत्। परद्रव्यम् अहं स्वीकरोमि, अहम् अपहरामि, स्वायत्तीकरोमि इति न भवेत्। इदानीं किञ्चन मृत्पिण्डम् अस्ति, लोष्टम् अस्ति, कुत्रचित् मार्गे गच्छामः, लोष्टं भवति, तद्विषये अस्माकं का भावना भवति? लोष्टं स्वीकृत्य अहं किं कुर्याम्? तत्तु धनं न अथवा सुवर्णं न, अतः लोष्टविषये अस्माकं मोहः न भवति। तदावश्यकम् आनीय गृहे रक्षणीयम् इति वयं न चिन्तयामः। अतः लोष्टवत् भावना भवेत्। परद्रव्येषु, इतरेषां द्रव्येषु का भावना भवेत्? किं चिन्तनीयम् इत्युक्ते लोष्टम् इव चिन्तनीयम्। लोष्टवत्। आत्मवत् सर्वभूतेषु, सर्वेषु जीविषु अपि अस्माभिः कथं चिन्तनं कर्तव्यम् इत्युक्ते आत्मवत्। मम यथा सुखदुःखानि सन्ति तथैव इतरेषामपि भवति, इतरेषां प्राणिनां भवति, मनुष्याणां भवति, सर्वेषामपि भवति। यथा मम दुःखं भवति, मम वेदना भवति, मम सङ्कटं भवति, मम सन्तोषः भवति, तथैव अन्येषु अपि इति यः चिन्तयति, अन्यथा इतरेषां कष्टं न अवगम्यते अस्माभिः। मम एव कष्टं सर्वदा, इतरे सर्वे सुखेन सन्ति इति वयं चिन्तयामः। सर्वेषामपि तेषां स्तरे, तेषां लेवल् मध्ये इति वदामः, किमपि भवितुम् अर्हति। अतः सर्वभूतेषु, सर्वप्राणिषु, सर्वजीविषु, सर्वजन्तुषु, ह्यः आगतं सर्वे तुष्यन्ति जन्तवः इति। सर्वजन्तुषु इत्युक्ते येषां जीवाः सन्ति ते सर्वे जन्तवः, प्राणिनः इति। सर्वजीविषु अपि आत्मवत् द्रष्टव्यं, भावना भवेत् अस्माकम् इति। एवं रीत्या यः पश्यति, यः जनः चिन्तयति इत्यर्थः। एवं रीत्या चिन्तयित्वा व्यवहारं करोति चेत् सः वस्तुतः पण्डितः, बुद्धिमान्, विद्वान्, बुधः इति भिन्नभिन्नरीत्या पदप्रयोगं कर्तुं शक्नुमः। परदारेषु, परस्त्रीषु मातृवत् भावना, परद्रव्येषु लोष्टवत्, इतरेषां द्रव्यविषये लोष्टम् इति भावना, सर्वभूतेषु आत्मवत् इति यः पश्यति। एवं चिन्तयामः चेत् कदापि कुत्रापि समस्या एव न जायेत। यः पश्यति, एवं यः चिन्तयति इत्यर्थः, सः पण्डितः। पश्यति इति दृश्यधातुः, लट्लकारः प्रथमपुरुषः एकवचनं, तन्नाम वर्तमानकालः।
परस्त्रीषु मातृभावना, परद्रव्येषु लोष्टभावना, लोष्टमिव चिन्तनं, सर्वभूतेषु आत्मवत् अहम् इव। आत्मवत् इत्युक्ते स्वस्य यथा कष्टादिकं सुखादिकं सः चिन्तयति तद्वत् आत्मवत् इति यः चिन्तयति सः पण्डितः। यः सः एतत् सर्वं युगलपदं भवति सामान्यतः। यः सः, या सा, यत् तत्, यत्र तत्र एवं यः पश्यति, यः चिन्तयति सः पण्डितः। सर्वाणि पदानि विभक्तानि एव सन्ति अत्र, कोऽपि सन्धिः वा किमपि नास्ति अत्र। सर्वभूतेषु दारेषु भावार्थः। इतरेषां पत्न्यः मातृवत् द्रष्टव्याः। मृत्पिण्डमिव भावः भवेत् परद्रव्यदर्शने। अन्येषां सम्पदः दर्शनेन आशा दुराशा वा न स्यात्, न भवितव्यं, न भवेत्, अपि तु निर्लिप्तता स्यात्। निर्लिप्तता, निर्व्यामोहः इति वदामः। तत्र आशा न भवति, निर्लिप्तता भवेत्। सर्वान् प्राणिनः आत्मवत् पश्येत्। सर्वान् प्राणिनः यदुक्तं मया, येषां प्राणाः सन्ति सर्वे प्राणिनः। सर्वान् प्राणिनः अथवा सर्वान् जीविनः आत्मवत् पश्येत्। स्वस्य यथा सुखं दुःखं च भवति तथा अन्येषामपि भवति इति सः जानीयात्। तादृशः जनः पण्डितः इति कथ्यते। कथ्यते इति नास्ति, अस्माभिः अध्याहारः करणीयः इति अस्य भावार्थः। एवं 5 श्लोकाः अस्माभिः अद्य पठिताः। अग्रिम सुभाषितम् अथवा अग्रिम श्लोकम् वयम् अग्रिमकक्षायाम् आगामि सप्ताहे पठिष्यामः। इदानीं मुरळीकृष्ण महोदयः किमपि वक्तुम् इच्छति इति मन्ये, प्रष्टुं वा किमपि? भगिनी, मुरळीकृष्णः। मुरळीकृष्ण गोपाल इति अस्ति। अलाउ टू टॉक कृतवती भगिनी। किमर्थं न म्यूट् एव अस्ति? न जानामि खलु, कोऽपि अत्र कुर्वती अस्मि, न आगच्छति। महोदय श्रूयते वा? मुरळीकृष्ण महोदय, भवतीम् अहं को होस्ट् कृतवती खलु? सः श्रोतुं न शक्नोति, सः प्रायः सः वक्तुं न शक्नोति भगिनी। किमर्थम् अहं न जानामि। सत्यं भगिनी। न, भवतीं तु अहं एतत् कृतवती अस्मि। अन्यः कोऽपि अस्ति वा? सः आदौ एव हस्तम् उत्तोलितवान्। न भगिनी, अन्य कोऽपि हस्तं न उन्नीतवन्तः। इदानीमेव जयराम महोदयः। तत्र नमस्ते आचार्य। अत्र एतत् कथम् अभवत्? इदानीं तस्य न अभवत्, तस्य कथम् अभवत्? अस्तु महोदय वदतु, जयराम महोदय। लघु प्रश्नः अस्ति अत्र। जामीभिः तद् भवान् पृच्छति इति अहं जानामि स्म। दीर्घस्वरं जामिः इत्युक्ते जामिभिः इत्येव भवितव्यं खलु? तत्र जामीभिः वा जामीभिः वा एकवारं पश्यामि। तत्र किञ्चित् ममापि सन्देहः आसीत्, अतः प्रायः मम सन्देहः एव भवतः अपि सन्देहः भवन्ति इति मन्ये।
तद् विकल्परूपं भवति किं? भवितुम् अर्हति, किन्तु अस्तु, तत्र जामिः इति अस्ति कुत्र सत्यं सत्यं जामि। कोशे परन्तु तद् एवं मतिः इव चलति वा किञ्चित् द्रष्टव्यम्, अहं दृष्ट्वा सूचयामि महोदय, दृष्ट्वा अस्तु, वदामि। धन्यवादः, मिलामः, सर्वेभ्यः नमस्कारः।